प्रधानमंत्री नरेंद्र मोदी अद्य एनडीटीवी वर्ल्ड समिट 2024 द इंडिया सेंचुरी इति कार्यक्रमं संबोधयेत्। प्रधानमंत्री एतां सूचनां एक्स इति सामाजिकान्तर्जालपटले ख्यापितवान्। तत्र सः लिखितवान् यत् भारतस्य विकासगतिः वस्तुतः विश्वस्य ध्यानाकर्षणं करोति। अस्माकं युवशक्तिः अस्मद्देशं नूतनोन्नतशिखरं नेष्यति। वैश्विकस्तरे वयं कथम् उज्ज्वलस्थानं भजमानाः स्मः एतस्मिन् विषये अथ भारतस्य प्रगतिविषये अपि अहं तत्र वदिष्यामि इति। प्रधानमंत्री नरेंद्र मोदी काजान नगरे आयोजयिष्यमाणे षोडशे ब्रिक्स शिखर सम्मेलने सहभागार्थम् अक्टोबर मासस्य 22 दिनाङ्के रशिया देशं प्रति प्रस्थास्यति। विदेशमन्त्रालयानुसारं प्रधानमंत्री तत्र ब्रिक्स समूहस्य नेतृभिः अथ अन्यैः आमन्त्रितैः गणमान्यैः समं द्विपक्षीयाः मन्त्रणाः अपि समाचरिष्यति। प्रधानमन्त्रिणः एषा रशिया देशस्य यात्रा राष्ट्रपतेः व्लादिमीर् पुतिन् इत्येतस्य निमन्त्रणपुरस्सरम् आयोज्यते। ब्रिक्स समूहे नवसदस्यानां विस्तारानन्तरम् एतत् प्रथमं शिखरसम्मेलनमस्ति, यद्धि प्रमुखवैश्विकप्रकरणेषु चर्चार्थं नेतृभ्यः एकं महत्त्वपूर्णं मञ्चं प्रदास्यति। अवधेयं यत् ब्रिक्स शिखर सम्मेलने एतस्मिन् 24 देशानां नेतारः अथ आहत्य 32 देशानां प्रतिनिधिमण्डलानि सहभागितां समाचरिष्यन्ति। प्रधानमंत्री नरेंद्र मोदी गतदिने वाराणस्याम् आर्जे शंकर नेत्रचिकित्सालयम् उद्घाटितवान्। एतस्मिन् चिकित्सालये जनाः नेत्रसम्बद्धानां विभिन्नसमस्यानाम् उपचारं प्राप्स्यन्ति। नेत्रचिकित्साक्षेत्रे विश्वस्तरीयाः सुविधाः अत्र उपलब्धाः भवेयुः, येन जनाः लाभान्विताः स्युः। प्रधानमंत्री एतस्मिन् अवसरे चिकित्सालयं निरीक्षितवान् अथ उपलब्धानां सुविधानां विषये अभिज्ञातवान्। तत्रैव प्रधानमंत्री कतिपयेभ्यः बालेभ्यः उपनेत्राणि अपि प्रदत्तवान्। प्रधानमंत्री एतस्मिन् अवसरे काञ्चीकामकोटिपीठस्य शंकराचार्यस्य श्री शंकर विजयेन्द्र सरस्वती स्वामिनः आशीर्वादमपि स्व्यकरोत्। स्वीये संबोधने प्रधानमंत्री श्री काञ्चीकामकोटिपीठस्य गुरुपरम्परया प्राप्तम् आशीर्वादमपि उल्लिखितवान्। अथ वाराणस्यां स्थापितम् आर्यशंकर नेत्रचिकित्सालयमपि प्रशस्तवान्। प्रधानमंत्री सविश्वासमुक्तवान् यत् प्रभूतमात्रायां निर्धनजनानाम् अत्र सेवा भविष्यति। चिकित्सालयः एषः आध्यात्मिकतायाः आधुनिकतायाः च संगमरूपः अस्ति इत्यपि प्रधानमंत्री वर्णितवान्। काशी की पहचान अनंत काल से धर्म और संस्कृति की राजधानी के रूप में रही है। अब काशी यूपी के पूर्वांचल के बड़े आरोग्य केंद्र हेल्थ केयर हब के रूप में भी विख्यात हो रहा है। बीएचयू में ट्रॉमा सेंटर हो, सुपर स्पेशलिटी अस्पताल हो, दीनदयाल उपाध्याय अस्पताल और कबीर चौरा अस्पताल में सुविधाएं बढ़ाना हो, बुजुर्गों के लिए सरकारी कर्मचारियों के लिए विशेष अस्पताल हो, मेडिकल कॉलेज हो, ऐसे अनेक कार्य काशी में बीते एक दशक में हुए हैं। प्रधानमंत्री तत्रैव संबोधितवान् यत् विगत प्रशासनैः पूर्वांचल प्रभृति क्षेत्रेषु स्वास्थ्य सेवादिषु अवधानं नैव कृतं, परमस्माकं प्रशासने विगते दशके आधुनिक चिकित्सा सुविधा क्षेत्रे महत्कार्यं सम्पन्नतां गतमस्ति। वाराणस्याम् आर्जे शंकर नेत्रचिकित्सालयीय कार्यक्रमे श्री काञ्चीकामकोटिपीठस्य शंकराचार्याः जगद्गुरवः श्री शंकर विजयेन्द्र सरस्वती स्वामिनः प्रधानमन्त्रिणः नरेंद्र मोदिनः नेतृत्वं प्रशस्तवन्तः। प्रत्येकं जनस्य विकासं सुनिश्चित्य कार्यं कुर्वतः प्रधानमन्त्रिणः मोदिनः प्रयासान् स्वामिनः उल्लिखितवन्तः। विशेषरूपेण धर्मसंस्कृत्योः विकासाय मोदीवर्यस्य योगदानम् एते स्मारितवन्तः। स्वामिनः स्वीये संबोधने अयोध्यायां श्रीरामजन्मभूमि मंदिर निर्माणस्य उल्लेखमपि कृतवन्तः। ऐसे ईश्वर का कृपा नरेंद्र दामोदर दास जी
के प्रति ईश्वर का कृपा कारण और संतों का आशीर्वाद के कारण इनका जो सरकार है एनडीए नरेंद्र दामोदर दास का अनुशासन जो भी सरकार है वो प्रजा का सुरक्षा के लिए, सुविद्या के लिए, सुभिक्षा के लिए काम कर रहा है। ये विश्व में आदर्श सरकार के रूप में चैतन्य के साथ, जानकारी और जागृति के साथ जानवर सहित सबका कल्याण के लिए ये सरकार के तरफ से बहुत सुंदर काम हो रहा है। जम्मू कश्मीर क्षेत्रस्य गांदरबल जनपदस्य गगनगीर इत्यत्र आतङ्क्याक्रमणानन्तरं सम्पूर्णक्षेत्रे बृहद् अन्वेषणाभियानं प्रवर्तमानम् अस्ति। गृहमन्त्री अमितशाहः उक्तवान् यत् एतस्मिन् जघन्यकृत्ये संलग्नान् जनान् न कथमपि निर्मोक्ष्यते। तैः अस्माकं सुरक्षाबलानाम् अत्यन्तं प्रबलप्रतिक्रियायाः सामुख्यं करणीयं भविष्यति। आतङ्किभिः गुण्डक्षेत्रे सुरङ्गनिर्माणस्थले गोलिकावर्षणं कृतं, यत्र 6 श्रमिकाः मृत्युमुपगताः। एतस्मिन् आक्रमणे बहवः श्रमिकाः व्रणिताः अपि सन्ति। जम्मूकश्मीरक्षेत्रस्य संभागीयायुक्तः उपायुक्तः च आक्रमणे व्रणितानां स्थितिं ज्ञातुं चिकित्सालयं प्राप्तवन्तौ। निर्वाचनसज्जताः आलक्ष्य भाजपा इत्येतस्य दलस्य अद्य प्रमुखोपवेशनं भवेत्। एतस्य उपवेशनस्य अध्यक्षतां भाजपा दलस्य राष्ट्रीय अध्यक्षः JP नड्डा इत्यसौ कुर्यात्। तत्र उपवेशने प्रदेशाध्यक्षान् समेत्य संघटनमहामन्त्रिणः अन्येऽपि पदाधिकारिणः च सम्मिलिताः भवेयुः। इंडी इत्याख्यायां संयुत्यां प्रवर्तमाने संघर्षकाले कांग्रेस निर्वाचनसमितिः महाराष्ट्र-झारखण्ड प्रत्याशिनां नामसु अद्य विचारं कुर्यात्। झारखण्डराज्ये तावत् आजसू इत्येतेन दलेन स्वीया प्रथमा सूचिः प्रकाशिता अस्ति। कोलकाता नगरस्य आर्जिकर चिकित्सा महाविद्यालये कनिष्ठचिकित्सिकया सह क्रूरताप्रकरणे विरोधप्रदर्शनं कुर्वतां कनिष्ठचिकित्सकानां प्रतिनिधिमण्डलेन सह अद्य पश्चिमबङ्गालराज्यस्य मुख्यमन्त्री ममता बनर्जी निर्धारिते उपवेशने सम्मिलिता भवेत्। अवधेयं यत् उपवेशनात् पूर्वं मुख्यसचिवेन आमरणविरोधप्रदर्शने उपविष्टानां चिकित्सकानां प्रदर्शनं समापयितुं कथितमासीत्। यद्धि चिकित्सकानां प्रमुखसंघटनेन पश्चिमबङ्गाल कनिष्ठचिकित्सकमञ्च इत्यनेन अस्वीकृतं। तेषां कथनमस्ति यत् ते एतस्मिन् विषये स्वस्य याचनाः विस्तरेण उपवेशने उपस्थापयेयुः इति। बहराइच हिंसा प्रकरणस्य आरोपिणां विरुद्धं उत्तरप्रदेश प्रशासनस्य बुलडोजर इत्यनेन कार्याचरणम् इलाहाबाद उच्च न्यायालयस्य लखनऊ-पीठेन 15 दिनानि यावत् स्थगितं। तत्रैव आरोपिभिः उच्चतमन्यायालये याचिकामाध्यमेन प्रशासनम् आरोपितं यत् उत्तरप्रदेशप्रशासनम् उच्चतमन्यायालयस्य आदेशविरुद्धं दण्डाचरणं करोति इति। देशस्य राजधानी नवदिल्ली एतेषु दिवसेषु निरन्तरं वायुप्रदूषणमयी अनुभूयते। राजधान्याम् AQI इत्यस्य अर्थात् वायुगुणवत्तासूचकाङ्कस्य स्थितिः अतीव चिन्त्या अस्ति। इतोप्यधिकम् अत्रत्यं यमुनानदीगतं जलमपि अधिकफेनिलं दरीदृश्यते। प्रदूषणस्य स्थितिः एतादृशी अस्ति यत् नेत्रेषु दाहः, कण्ठवेदना, श्वासप्रश्वासगतः अवरोधः अथ अनेकाः समस्याः जनेषु दृश्यमानाः सन्ति। उत्तरभारते वर्धमानस्य प्रदूषणस्य सन्दर्भे शस्यगतापशिष्टपदार्थानां ज्वालनम् अत्यधिकं दुष्प्रभावकरम् इति संसूच्यते। एतद् मनसि निधाय उत्तरप्रदेशस्य हापुड़-जनपदे एकः निर्माणी संचालकः कृषकेभ्यः 1 किलोग्राममिताय शस्यानाम् अपशिष्टसङ्कुलाय इक्षुपत्रसङ्ग्रहणाय च प्रायः 3 रूप्यकमितं मूल्यं प्रदाय जैविकम् इष्टिकास्वरूपान्वितम् इन्धनं निर्माति। एतत् हि इन्धनं निर्माण्यां विशेषरूपेण समुपयुज्यते, यस्मात् प्रदूषणस्य बहुधा समापनम् अनुभूयते।
भारत न्यूजीलैंड दलयोः मध्ये बेंगलुरुनगरे क्रीडिता क्रिकेट क्रीडायाः प्रथमनिकषस्पर्धा पञ्चमे दिवसे न्यूजीलैंड दलेन 8 सारल्येन विजिता। स्वीयद्वितीयायां पाल्यां न्यूजीलैंड दलसमक्षं विजयाय 7+1 धावनाङ्कानां लक्ष्यं विनिर्धारितमासीत्, यत् क्रीडकद्वयः हानिपूर्वकम् एव न्यूजीलैंड दलेन आसादितम्। तावदितः पूर्वं भारतीयदलेन स्वीयप्रथमपाल्यां केवलाः 46 धावनाङ्काः एव अर्जिताः आसन्। ततः द्वितीयपाल्यां यद्यपि भारतीयदलेन भद्रतरप्रदर्शनं विधाय 62+400 धावनाङ्काः योजिताः, यत्र सरफराज खान इत्यसौ 150 धावनाङ्कानां, ऋषभपन्तः च 99 धावनाङ्कानां विशेषं योगं विहितवन्तौ, तथापि न एतद् भारताय पर्याप्तम् असिद्ध्यत्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।